नमस्कार मित्राणि, शुभसन्ध्या। अद्य वयं चर्चां कुर्मः भारतीयदर्शनशास्त्रेषु तृतीयभागे न्यायदर्शनसम्पर्के। पूर्वं वयम् आस्तिकदर्शनस्य भागद्वयं दृष्टवन्तः, यत्र साङ्ख्यदर्शनं पुनश्च ह्यः एव योगदर्शनविषये चर्चां कृतवन्तः। तस्य क्रमानुसारम् अद्य न्यायदर्शनविषये चर्चां कुर्मः, जानीमः एतस्य प्रवर्तकः कः अस्ति, पुनश्च न्यायदर्शनविषये अपि सामान्यरूपेण संक्षिप्तपरिचयमपि प्राप्नुमः। अन्ते पुनश्च परीक्षोपयोगिनः केचन प्रश्नाः सन्ति, तेषामपि अभ्यासं कुर्मः एव। ये खलु शिक्षाशास्त्रिनिमित्तं सिद्धतां कुर्वन्ति, तेषां कृते तु सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति एव। यतोहि एतस्मात् अत्र केवलं सारांशः अस्ति एव, दर्शनशास्त्रस्य सम्पूर्णं सारांशम् अत्र एव वर्तते। अतः सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति तेषां कृते एव। प्रारम्भं कुर्मः एव। पश्यामः न्यायदर्शनम् इत्युक्ते किं, पुनश्च तस्य प्रवर्तक इत्यादि विषये एव। दर्शनशास्त्रं तु जानन्ति एव, दर्शनं द्विविधमस्ति, एकम् आस्तिकम्, अन्यम् एकं भवति नास्तिकम्। आस्तिकं नाम ये वेदेषु विश्वसन्ति ते भवन्ति एव आस्तिकदार्शनिकः। नास्तिक इत्युक्ते ये खलु वेदेषु न विश्वसन्ति ते भवन्ति नास्तिकदर्शनः इति, नास्तिकदार्शनिकः इति। नास्तिकदार्शनिकेषु एव चार्वाकदर्शनं, बौद्धदर्शनं, जैनदर्शनं एवं प्रकारेण त्रिषु भागेषु विभक्ताः सन्ति। तत्रापि इतोपि भागत्रयं भवति। अनेन प्रकारेण नास्तिकदर्शनं षड् इति अपि जनानां मतः भवति। केषुचित् स्थानेषु नास्तिकदर्शनानां संख्या 3 इत्यपि वदन्ति एव। तथैव आस्तिकदर्शनानां विषये यदि पश्यामः चेत् षड् आस्तिकदर्शनानि सन्ति एव। एतत् सुनिश्चितं भवति एव। कति आस्तिकदर्शनानि सन्ति? षड् आस्तिकदर्शनानि सन्ति। केचते साङ्ख्यदर्शनं, यस्य रचनाकारः महर्षि कपिलः एव। आस्तिकदर्शनविषये चर्चा सञ्जाता एव। योगदर्शनमस्ति, योगदर्शनस्य रचनाकारः भवति महर्षि पतञ्जलिः एव। ह्यः एव महर्षि नाम योगदर्शनविषये चर्चां कृतवन्तः। पुनश्च अस्ति न्यायदर्शनं। न्यायदर्शनविषये अद्य चर्चां कुर्मः। वैषयिकदर्शन, पुनश्च वैषयिकदर्शन, मीमांसादर्शन, पुनश्च वेदान्तदर्शन। एतेषां विषये अपि परवर्ती समये सन्ने वयं चर्चामपि कुर्मः एव। अद्य अस्माकं यः चर्चायाः विषयवस्तु भवति तद्वर्तते एव न्यायदर्शनम् इति। न्यायदर्शनविषये एव अद्य विस्तृतरूपेण, विस्तृत इत्युक्ते न्यायदर्शनस्य सम्पूर्णं सारम् एव जानीमः एव। पश्यन्तु, न्यायदर्शनस्य यः प्रवर्तकः भवति ते वर्तन्ते अक्षपादगौतम अथवा गौतम ऋषि, महर्षि गौतम अपि वदन्ति। तस्य अपरनाम भवति अक्षपादगौतमः इति। बहूनां जनानां भिन्नं भिन्नं मतम् अस्ति। नाम गौतमतः कथम् अक्षपादगौतमः भवति, एतस्मिन् सन्दर्भे अपि एका कथा अपि वर्तते। विषयेऽस्मिन् अपि भिन्नरूपेण कदाचित् चर्चां कुर्मः। एतद् भवति किम्, अक्षपादगौतमः कः भवति? गौतम ऋषिः एव स्वयमेव भवति। गौतम महर्षि गौतम एव न्यायदर्शनस्य अपि प्रवर्तकः भवति एव। प्रश्न पृच्छति एव, न्यायदर्शनस्य कः प्रवर्तकः? भवान् तत्र लेखितुं पारयन्ति अक्षपादगौतमः अथवा महर्षि गौतमः इति। उभयं यत्किमपि भवति तद् उभयं शुद्धमेव भवति। महर्षि गौतमः भवतु अथवा अक्षपादगौतमः, उभयं शुद्धमेव भवति एव। अत्र भवन्तः पश्यन्ति, यथा साङ्ख्य इत्युक्ते किं वयं ज्ञातवन्तः, योग इत्युक्ते किं तदपि ज्ञातवन्तः, योगम् इत्युक्ते किं वयं ज्ञातवन्तः, साङ्ख्यम् इत्युक्ते किं तदपि ज्ञातवन्तः। तथैव न्यायदर्शनं, दर्शनम् इत्युक्ते तु किं जानन्ति एव, किन्तु न्यायदर्शनम् इत्युक्ते किं, न्याय इति शब्दस्य को अर्थः, एतदिदानीं प्रारम्भिकसमये जानीमः एव। नियते विवक्षितार्थः अनेन इति न्यायः। नियते विवक्षितार्थः अनेन इति न्यायः। अर्थात नियते, नियते इत्युक्ते नयति, विवक्षित अर्थ इत्युक्ते शब्दस्य अथवा कार्यस्य प्रमुख अर्थं प्रति, ज्ञानं प्रति यः नयति, प्रकृत ज्ञानं प्रति यः नयति, तदेव उच्यते न्यायः इति। इदानीं पश्यन्तु, जनाः सम्प्रति कुत्र गच्छन्ति? न्यायालयं प्रति गच्छन्ति। न्यायस्य आलयः भवति न्यायालयः, न्यायानाम् आलयः भवति एव न्यायालयः भवति। इत्युक्ते तत्र किं भवति? न्यायालये किं भवति? प्रकृत सत्यं प्रति एव न्यायशास्त्रं नयति, तदेव भवति न्यायः इति। प्रत्येकस्य शब्दस्य एव महत्त्वं पश्यन्तु कथा अस्ति संस्कृते। न्याय इत्युक्ते प्रकृत सत्यं प्रति यः नयति तदेव उच्यते न्यायम् इति। पश्यामः चेत् न्यायदर्शने 16 पदार्थाः सन्ति। कदाचित् प्रश्नाः भवन्ति एव, न्यायदर्शने कति पदार्थाः सन्ति? भवन्तः उल्लेखयितुम् अर्हन्ति। 16 पदार्थाः सन्ति एव। यथा साङ्ख्यदर्शने आसीत् 25 तत्त्वानि, तथैव
योगदर्शने अपि षड्विंशति तत्त्वानि आसन् तथैव न्यायदर्शने किम् अस्ति 16 पदार्थाः सन्ति एव के च ते 16 पदार्थाः प्रारम्भिकसमये प्रमाणाः प्रमाण अपि चतुर्षु भागेषु विभक्तः एव अनन्तरं भवति प्रमेयं प्रमेयं किं भवति 12 भागेषु विभक्ताः भवन्ति प्रमाणाः चतुर्षु भागेषु विभक्ताः प्रमेयं भवति 12 भागेषु विभक्ताः सन्ति सामान्यरूपेण एतेषां विषये चर्चां कुर्मः संशयः प्रयोजनं प्रयोजनम् इत्युक्ते तु जानन्ति एव आवश्यकं संशयः इत्युक्ते यत् सन्देहः भवति पुनश्च दृष्टान्तः दृष्टान्तः इत्युक्ते उदाहरणं परवर्ती समये अस्ति सिद्धान्तः चत्वारः सिद्धान्ताः सन्ति एव अवयवः तर्कः निर्णयः वादः जल्पः वितण्डता हेत्वाभासः हेत्वाभासः अपि पञ्च हेत्वाभासः सन्ति छलः त्रिविधाः सन्ति जातिः निग्रहस्थानम् एवं प्रकारेण कति नाम पदार्थाः सन्ति 16 पदार्थाः सन्ति कुत्र सन्ति न्यायदर्शने न्यायदर्शने कति पदार्थाः सन्ति 16 पदार्थाः सन्ति एकवारं पुनश्च एकवारं भवन्तः स्मरणे स्थापयन्तु प्रारम्भिकसमये अस्ति प्रमाण 4 प्रमाणाः 12 प्रमेयम् अनन्तरं संशयः प्रयोजनं दृष्टान्तः 4 सिद्धान्तः अवयवः तर्कः निर्णयः वादः जल्पः वितण्डता हेत्वाभासः पञ्चहेत्वाभासः छल त्रिविध छलः जाति निग्रह स्थानम् एवं प्रकारेण न्यायदर्शने 16 पदार्थाः सन्ति एव एतस्य पीडीएफ अपि अहं प्रेषयामि मम टेलिग्राम चैनल मध्ये काचित् समस्या सम्प्रति दृश्यते तस्य समाधानम् अपि न भवति अतः किञ्चित् विलम्बः भवति किन्तु अस्य निश्चयेन एतस्य समाधानं कृत्वा अवश्यं भवन्तः एतस्य पीडीएफ अपि प्राप्स्यन्ति एव न्यायदर्शने वयं पश्यामः चेत् 4 प्रमाणानि सन्ति एव प्रमाणविषये दृष्टवन्तः एव 16 पदार्थाः सन्ति 16 पदार्थेषु प्रथमं पदार्थं भवति एव अस्माकं प्रमाणम् इति न्यायदर्शने कति प्रमाणानि सन्ति नाम 16 प्रमाणानि क्षम्यतां 4 प्रमाणानि सन्ति एव पदार्थाः 16 भवन्ति किन्तु प्रमाणानि 4 प्रमाणानि सन्ति एकं किम् अस्ति प्रारम्भिकसमये प्रारम्भिकसमये प्रत्यक्षम् इति एकं प्रमाणं भवति एव प्रत्यक्षम् इत्युक्ते किं यथा चक्षुः पुरतः यद् भवति तदेव उच्यते प्रत्यक्षम् इति यथा भवन्तः वक्तुम् अर्हन्ति एव चक्षुः पुरतः किं भवति इत्युक्ते सामान्यरूपेण भवन्तः वक्तुम् अर्हन्ति भवन्तः रेलस्थानके सन्ति चक्षुः पुरतः एव रेलयानम् एकं गच्छति तदेव उच्यते प्रत्यक्षम् इति प्रत्यक्षम् इत्युक्ते किं वयम् अस्माकं चक्षुः पुरतः यत्किमपि साक्षात् पश्यामः तदेव प्रत्यक्ष इति उच्यते अहं यत्किमपि वदामि यत्किमपि अत्र भवतां पुरतः स्थापयामि तत्सर्वं यूट्यूब् मध्ये प्रत्यक्षरूपेण उपलभ्यते एव अतः तदपि प्रत्यक्ष भवितुम् अर्हति एव तथैव यानेन कश्चन गच्छति यानेन ततः यानतः अधः पतति तदपि प्रत्यक्ष भवति एव अनन्तरम् अस्ति अनुमानम् अनुमानम् इत्युक्ते गेस् इति कृत्वा खलु वदन्ति यथा भवन्तः गृहे सन्ति इदानीं यानस्य रेलयानस्य पा इति शब्दं भवन्तः श्रुतवन्तः इति इदानीं तत् शब्दं श्रुत्वा भवन्तः किं ज्ञातः चिन्तितवन्तः यद् रेलयानं स्यात् इति न तु रेलयानं सत्यं नास्ति तदेव रेलयानम् अस्ति इति कदाचित् बाइक् यानस्य अपि ध्वनिः भवितुम् अर्हति किन्तु भवन्तः किं चिन्तितवन्तः अनुमानं कृतवन्तः यद् तद् रेलयानं भवितुम् अर्हति इति अतः तद् उच्यते एव अनुमानम् इति प्रमाणचत्वारि सन्ति खलु प्रारम्भिकसमये किम् अस्ति प्रत्यक्षं द्वितीयम् अस्ति अनुमानम् अनन्तरम् अस्ति उपमानं पुनश्च चतुर्थः अस्ति शाब्दः एवं प्रकारेण 4 प्रमाणानि सन्ति एव प्रारम्भिकसमये अनुमानं क्षम्यतां प्रत्यक्षं द्वितीय अनुमानं तृतीय उपमानं चतुर्थे शाब्दः एवं प्रकारेण 4 भागेषु एव न्यायदर्शनस्य प्रमाणानि विभक्तानि सन्ति एव परवर्ती समये अस्ति 12 प्रमेयानि कति प्रमेयानि सन्ति 12 प्रमेयानि सन्ति प्रारम्भिकसमये पुनश्च किञ्चित् स्मरणे स्थापयन्तु 4 प्रमाणानि सन्ति 12 प्रमेयानि सन्ति के च ते प्रमेयानि यथा आत्मा शरीरम् अर्थः बुद्धिः अपवर्गः मनः इन्द्रियः द्वेषः प्रत्याभावः फलं दुःखम् एवं प्रकारेण कति सन्ति एव एतेषां संख्या भवति 12 एकवारं गणनां कुर्वन्तु आत्मा शरीरम् अर्थः बुद्धिः अपवर्गः मनः इन्द्रियं प्रवृत्ति द्वेषः प्रत्याभाव फलं पुनश्च दुःखम् एवं प्रकारेण कति सन्ति एव एतेषां संख्या भवति 12 प्रमेयानि सन्ति प्रश्नः कदाचित् आगन्तुम् अर्हति एव न्यायदर्शने कति पदार्थाः सन्ति
इत्युक्ते 16 पदार्थाः सन्ति। न्यायदर्शने प्रमाणानां संख्या का अस्ति न, न्यायदर्शने प्रमाणानां संख्या भवति 4। न्यायदर्शनस्य कति प्रमेयानि सन्ति वा न्यायदर्शने कति प्रमेयानि सन्ति इत्युक्ते 12 प्रमेयानि सन्ति एव। अतः एतत् सर्वं निजे स्मरणे स्थापनीयमेव। परवर्ती अग्रे पश्यामः। एतत् दृष्टवन्तः एव प्रारम्भिकसमये कति प्रमाणानि सन्ति पुनश्च कति प्रमेयानि सन्ति। सम्प्रति पश्यन्तु कति सिद्धान्ताः सन्ति एव। इदानीं सिद्धान्तानां संख्या यदि पश्यामः चेत् 4 सिद्धान्ताः सन्ति। न्यायदर्शने सिद्धान्तानां संख्या का अस्ति 4 भवति एव। यथा सर्वतन्त्रसिद्धान्तः प्रथमं भवति सर्वतन्त्रसिद्धान्तः। परवर्ती समये अस्ति प्रतितन्त्रसिद्धान्तः। सर्वतन्त्रसिद्धान्तः द्वितीयं भवति प्रतितन्त्रसिद्धान्तः इति सिद्धान्तः द्वितीयम् अभवत्। परवर्ती समये अस्ति अधिकरणसिद्धान्तः। तृतीयं भवति अधिकरणसिद्धान्तः। चतुर्थं भवति अभ्युपगमसिद्धान्तः। तृतीयं भवति अभ्युपगमसिद्धान्तः। एवं प्रकारेण नाम कति सिद्धान्ताः सन्ति 4 सिद्धान्तानि सन्ति एव। 4 सिद्धान्ताः सन्ति। सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तः। एवं प्रकारेण 4 सिद्धान्ताः सन्ति एव। परवर्ती समये अस्ति न्यायदर्शने 5 कर्मणि सन्ति। न्यायदर्शनस्य कर्माणां संख्या का अस्ति 5 भवति। उत्क्षेपणम्, अपक्षेपणम्, आकुञ्चनं, प्रसारणं, गमनम्। एवं प्रकारेण न्यायदर्शनस्य कर्माणां संख्या का अस्ति 5 कर्मणि सन्ति एव। उत्क्षेपणं पुनश्च अपक्षेपणम्, आकुञ्चनं, प्रसारणं, गमनम्। एवं प्रकारेण 5 कर्मणि सन्ति एव। परवर्ती समये अस्ति न्यायदर्शने पदार्थानां संख्या अपि किञ्चित् स्मरणे स्थापयन्तु। न्यायदर्शनस्य पदार्थानां संख्या भवति 7। 5 कर्मणि, 4 सिद्धान्ताः, पुनश्च 4 प्रमाणानि, 12 प्रमेयानि। 4 प्रमाणानि, 12 प्रमेयानि। एवं प्रकारेण संख्या भवति एव। कति पदार्थाः सन्ति 7 पदार्थाः सन्ति। केचते द्रव्यं, गुणः, कर्मः, सामान्यः, विशेषः, समवायः, अभावः। एवं प्रकारेण न्यायदर्शने पदार्थानां संख्या भवति 7 एव। पुनश्च एकवारं किञ्चित् स्मारयामि, किञ्चित् स्मरणे स्थापयन्तु एव, अत्यन्तं महत्त्वपूर्णं भवति। सिद्धान्तानां संख्या भवति 4। सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तः। तथैव कर्माणां संख्या भवति उत्क्षेपणकर्म, अपक्षेपणम्, आकुञ्चनं, प्रसारणं, गमनम्। एवं प्रकारेण 5 कर्मणि सन्ति एव। तथैव पदार्थानां संख्या पश्यन्तु। द्रव्यं, गुण, 7 पदार्थाः सन्ति। द्रव्यं, गुणः, कर्मः, सामान्यः, विशेषः, समवायः, अभावः। एवं प्रकारेण 7 पदार्थाः सन्ति एव। एतत् संक्षिप्तं कश्चन विवरणीं भवति न्यायदर्शनस्य एव। सम्प्रति प्रश्नोत्तराणां प्रति गच्छामः। केचन परीक्षोपयोगिनः प्रश्नाः सन्ति, तेषां प्रश्नानाम् आलोचनं कुर्मः एव। न्यायदर्शनस्य प्रवर्तकः एतेषु कः? अत्र प्रश्नः भवति एव। न्यायदर्शनस्य प्रथमः प्रश्नः अस्ति, न्यायदर्शनस्य प्रवर्तकः एतेषु कः अस्ति? 4 विकल्पाः सन्ति। सबरस्वामी, वात्स्यायनः, गौतमः, कणादः। एकवारं पुनश्च पश्यन्तु। न्यायदर्शनं ज्ञातवन्तः, सामान्यपरिचयः अपि अभवत् एव। न्यायदर्शनस्य प्रवर्तकः एतेषु कः एव? समीचीनम् उत्तरं ये जानन्ति वदन्तु एव कामेण्ट् बाक्स् मध्ये। एतेषु कः एव न्यायदर्शनस्य प्रवर्तकः भवति? पश्यामः चेत् गौतमः इति अत्र शुद्धम् उत्तरं भवति। ये केपि तृतीयविकल्पं चयनं कुर्वन्ति तेषां कृते बहु धन्यवादः। अत्र सम्यक् विकल्पः भवति एव गौतमः एव। एतस्य अपर एकं नाम अपि भवति अक्षपादगौतमः इति। अक्षपादगौतमः इति अपि एतस्य द्वितीयं नाम अपि भवति एव। अक्षपाद इति किमर्थम् अभवत् एतस्मिन् विषये नाम एकं बृहत् कथा भवति। कदाचित् तस्मिन् विषये स्वतन्त्र वीडियो रूपेण नाम स्थापयिष्यामि, किन्तु केवलम् एतत् स्मरणे स्थापयन्तु। न्यायदर्शनस्य प्रवर्तकः कः अस्ति? गौतमः अथवा अक्षपादगौतमः इति। परवर्ती कणादविषये तु जानन्ति एव, वैशेषिकदर्शनस्य भवन्ति एव महर्षि कणादः एव। सांख्यदर्शनस्य महर्षि कपिलः भवति। योगदर्शनस्य भवति महर्षि पतञ्जलि। अतः एते भिन्न भिन्न सन्ति एव। गौतमः कः अस्ति? न्यायदर्शनस्य प्रवर्तकः एव। परवर्ती प्रश्नं प्रति गच्छामः। न्यायदर्शने कति प्रमाणानि स्वीकृतानि?
वा स्वीक्रियते। न्यायदर्शने कति प्रमाणानि स्वीक्रियते एव? 3 4 5 6। न्यायदर्शने कति प्रमाणानि स्वीक्रियते? 3 4 5 6। समीचीनम् उत्तरं ये जानन्ति भवन्तः अपि तत्र कामेण्ट् बाक्स् मध्ये वदन्तु एव। न्यायदर्शनस्य प्रमाणानां संख्या का वर्तते? न्यायदर्शनस्य यदि पश्यामः चेत् पदार्थानां संख्या अस्ति 16 एव, तत्रैव प्रमाणमपि आगच्छति एव। अत्र समीचीनम् उत्तरं भवति न्यायदर्शने प्रमाणानां संख्या भवति एव 4। 4 प्रमाणानि एव न्यायदर्शने स्वीकृतानि एव। के च ते? प्रत्यक्षम् एकवारं स्मरणे स्थापयन्तु। न्यायदर्शनस्य कति प्रमाणानि स्वीक्रियते? नाम 4 प्रमाणानि स्वीक्रियते। अत्र ते प्रमाणानि भवन्ति प्रारम्भिकसमये अस्ति प्रत्यक्षं, पुनश्च अस्ति अनुमानं, पुनश्च अस्ति उपमानं, पुनश्च अस्ति शाब्दः। एवं प्रकारेण न्यायदर्शने कति प्रमाणानि स्वीक्रियते? 4 प्रमाणानि स्वीक्रियते। एकं भवति प्रत्यक्षं, पुनश्च अस्ति अनुमानं, उपमानं, शाब्दः। एवं प्रकारेण 4 प्रमाणानि अत्र न्यायदर्शने स्वीकृतानि एव। प्रश्न यदि भवति कति पदार्थाः स्वीकृताः इत्युक्ते 16 पदार्थाः, प्रमाणानि 4 एव। नव्यन्यायस्य प्रवर्तक आचार्यः कः अस्ति इति प्रश्नः अस्ति एव। प्रश्नः भवति नव्यन्यायस्य प्रवर्तक आचार्यः कः? नव्यन्यायस्य प्रवर्तक आचार्यः कः? गङ्गेश उपाध्यायः, धर्मकीर्तिः, ब्याण्डी, पुनश्च गौतमः। अत्र पश्यामः चेत् सम्यक् उत्तरं भवति नव्यन्यायस्य। यदि केवलं पृच्छति न्यायदर्शनस्य प्रवर्तकः कः, तर्हि तत्र भवन्तः अक्षपाद गौतम अथवा गौतम ऋषि इति लेखितुं पारयन्ति, किन्तु नव्यन्यायस्य प्रवर्तकः आचार्यः कः इत्युक्ते गङ्गेश उपाध्यायः इति तत्र सम्यक् उत्तरं भवति एव। एकवारं पुनश्च स्मरणे स्थापयन्तु। नव्यन्यायस्य प्रवर्तकः आचार्यः कः इत्युक्ते गङ्गेश उपाध्याय इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। न्यायदर्शने द्रव्याणि कति सन्ति? न्यायदर्शनस्य द्रव्याणां संख्या का अस्ति? 5 7 9 11। एवं प्रकारेण 4 विकल्पाः सन्ति 5 7 9 11। वदन्तु एव, ये केपि सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। न्यायदर्शने द्रव्याणां संख्या का अस्ति इति प्रश्नमस्ति एव। न्यायदर्शने द्रव्याणां संख्या का अस्ति? पश्यामः चेत् न्यायदर्शने द्रव्याणि भवन्ति। अत्र न्यायदर्शनस्य द्रव्याणां संख्या अस्ति 9। न्यायदर्शने 9 द्रव्याणि सन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। न्यायकुसुमाञ्जलि इति ग्रन्थस्य रचयिता कः? एकस्य ग्रन्थस्य नाम अस्ति न्यायकुसुमाञ्जलि। एतस्य न्यायकुसुमाञ्जलि ग्रन्थस्य रचनाकारः कः अस्ति? जयन्तभट्टः, वात्स्यायनः, गङ्गेश उपाध्यायः, उदयन आचार्यः। 4 विकल्पाः सन्ति एव। जयन्तभट्टः, वात्स्यायनः, गङ्गेश उपाध्यायः, उदयनाचार्यः। समीचीनम् उत्तरं ये जानन्ति तत्र अधोभागे लिखन्तु एव। एतेषु कः एव भवति? न्यायकुसुमाञ्जलि इति ग्रन्थस्य रचयिता एव। अत्र पश्यामः चेत् गङ्गेश उपाध्यायः भवति नव्यन्यायस्य प्रवर्तकः भवति एव गङ्गेश उपाध्यायः। अत्र प्रश्नं भवति एव, अत्र प्रश्नं पृच्छति न्यायकुसुमाञ्जलि इति ग्रन्थस्य रचनाकारः कः अस्ति? पश्यामः चेत् अत्र समीचीनं विकल्पः भवति एव उदयनाचार्यः। उदयनाचार्यः एव भवति न्यायकुसुमाञ्जलि इति ग्रन्थस्य रचनाकारः एव। परवर्ती प्रश्नं प्रति गच्छामः। एतत् किञ्चित् स्मरणे स्थापयन्तु। नव्यन्यायस्य रचनाकारः अथवा प्रवर्तकः भवति गङ्गेश उपाध्यायः। न्यायकुसुमाञ्जलि इति ग्रन्थस्य रचनाकारः भवति उदयनाचार्यः इति। परवर्ती प्रश्नं प्रति गच्छामः। न्यायदर्शनस्य सिद्धान्तो अस्ति। न्यायदर्शनस्य सिद्धान्तः किम् अस्ति? अथवा एतेषु किं न्यायदर्शनस्य सिद्धान्तः न भवति एव। सिद्धान्तविषये तु जानन्ति एव। न्यायदर्शनस्य कति सिद्धान्ताः सन्ति भवन्तः जानन्ति एव। न्यायदर्शने एव तु अस्माकं किं 4 सिद्धान्ताः सन्ति एव। ते च वर्तन्ते सर्वतन्त्रसिद्धान्तः, पुनश्च प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तः। सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, पुनश्च अभ्युपगमसिद्धान्तः। एवं प्रकारेण 4 सिद्धान्तः सन्ति एव। अतः प्रश्नं करोति न्यायदर्शनस्य सिद्धान्तो अस्ति। किं न्यायदर्शनस्य सिद्धान्तः किम् अस्ति? प्रधानकारणवादः, सत्कार्यवादः, परमकारणवादः, ब्रह्मकारणवादः। एतेषु 4 विकल्पेषु समीचीनविकल्पः किं भवति? वदन्तु एव। न्यायदर्शनसिद्धान्तो अस्ति। एतेषु नाम समीचीनं विकल्पः भवति न्यायदर्शनस्य सिद्धान्तः भवति प्रधानकारणवादः इति। मुख्यकारणवादः एव एतस्य प्रमुखसिद्धान्तः भवति एव।
चत्वारः सिद्धान्ताः तु सन्ति एव, किन्तु चतुर्षु सिद्धान्तेषु कश्चन सिद्धान्तः आगच्छति, कश्चन स्वतन्त्रनियमः आगच्छति, यद्भवति प्रधानकारणवादः इति। परवर्ती प्रश्नं प्रति गच्छामः। सप्तमप्रश्नः अस्ति मतानुसारेण ज्ञान अधिकरणम् अस्ति। न्यायदर्शनानुसारं ज्ञानम् अधिकरणम् अस्ति मनः, इन्द्रियम्, आत्मा, शरीरम्। मनः, इन्द्रियम्, आत्मा, शरीरम् एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। न्यायमतानुसारं ज्ञान अधिकरणम् अस्ति मनः, इन्द्रियम्, आत्मा, शरीरम्। पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव आत्मा इति। न्यायमतानुसारेण ज्ञान अधिकरणं, ज्ञान कस्य अधिकरणे भवति? आत्मयः अधिकरणे भवति एव। यदि आत्मनं वयं चिन्तयामः, यदि आत्मा चिन्तयति ज्ञानम् अधिकरणं करणीयम् इति, तेन किं भवति? स स्वयं नाम ज्ञानस्य अधिग्रहणं करोति एव। अतः समीचीनविकल्पः भवति न्यायमतानुसारेण ज्ञान अधिकरणम् अस्ति आत्मयः इति। परवर्ती प्रश्न पश्यन्तु। हेत्वाभासः कतिविधः? पूर्वमेव अहम् उक्तवान् हेत्वाभासविषये। हेत्वाभासः कतिविधः? द्विविधः, चतुर्विधः, त्रिविधः, पञ्चविधः। हेत्वाभासः कतिविधः इति प्रश्नमत्र करोति एव। द्विविधः, चतुर्विधः, त्रिविधः, पञ्चविधः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। पदार्थाः उक्तम् अहं, कति पदार्थानां संख्या अस्ति? 16 एव। तेषु 16 पदार्थेषु एव हेत्वार्थ इति एकः भागः अस्ति एव। तद् हेतुः कति भागाः सन्ति इति पृच्छति प्रश्नमत्र एव। हेत्वाभासः कतिविधः? द्विविधः, चतुर्विधः, त्रिविधः, पञ्चविधः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। हेत्वाभासः भवति त्रिविधः इति। हेत्वाभासः कतिविधः? त्रिविधः भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। गौतमेन अर्थः कति? गौतमस्य मतानुगुणं गौतमः कति पदार्थाः प्रतिपादितः एव। पदार्थानां संख्या का अस्ति? 9, 12, 16, 24। गौतमस्य मतानुसारं कति पदार्थाः सन्ति इति प्रश्नं करोति अत्र। क्षम्यताम्, अत्र हेत्वार्थवादः त्रिविधः नास्ति एव, हेत्वार्थवादः पञ्चविधः भवति। अहं भ्रमवशात् एव त्रिविधः इति उक्तवान्। हेत्वाभासः भवति पञ्चविधः एव। अत्र पश्यन्तु, गौतमेन प्रतिपादिताः पदार्थाः कति सन्ति? गौतमस्य मतानुसारं प्रतिपादितपदार्थाः कति सन्ति? पश्यामः चेत् अत्र समुचितविकल्पः भवति 16 पदार्थाः सन्ति। गौतमेन 16 पदार्थानां विषये एव उक्तमेव। एकवारं पश्यन्तु के च ते 16 पदार्थाः। पूर्वमपि अहं तस्मिन् विषये स्पष्टं कृतवान् आसम्। प्रमाणं, प्रमेयं, संशयः, प्रयोजनः, दृष्टान्तः, सिद्धान्तः, अवयवः, तर्कः, निर्णयः, वादः, जल्पः, वितण्डता, हेत्वाभासः, छलः, जाति, निग्रह, स्थानम्। एवं प्रकारेण गौतमेन 16 पदार्थानां विषये एव पूर्वमेव उक्तवान् एव। परवर्ती प्रश्नं प्रति गच्छामः। कति पदार्थाः सन्ति इत्युक्ते 16 पदार्थाः सन्ति एव। परवर्ती प्रश्नं प्रति गच्छन्तु। दशमः प्रश्नः अस्ति न्यायसूत्रे कति अध्यायाः सन्ति? न्यायसूत्रस्य अध्यायानां संख्या का वर्तते इति प्रश्नं करोति एव। 1, 2, 3, 4। न्यायशास्त्रे अध्यायानां संख्या कति अस्ति? अत्र समीचीनविकल्पः भवति एव। अत्र विकल्पेषु अपि नास्ति अपि। न्यायसूत्रे अथवा न्यायशास्त्रे प्रमाणानाम् अध्यायानां संख्या भवति 5 एव। अत्र समीचीनविकल्पः भवति 5। अत्र विकल्पेषु एव नास्ति 5 इति। अतः समीचीनविकल्पः भवति न्यायसूत्रे कति अध्यायाः सन्ति? 5 अध्यायाः सन्ति एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। 11 प्रश्नः अस्ति तर्कसङ्ग्रहस्य कर्ता कः? 11 प्रश्नः अस्ति तर्कसङ्ग्रह इति शास्त्रस्य रचनाकारः कः भवति? अन्नभट्टः, केशवमिश्रः, गौतमः, कणादः। पश्यामः चेत् अत्र समीचीनविकल्पः भवति अन्नभट्टः इति। तर्कसङ्ग्रहस्य एव रचनाकारः भवति अथवा कर्ता भवति अर्णभट्टः इति। गौतमं तु महर्षि गौतमम् अथवा अक्षयपादगौतमं तु जानन्ति एव, न्यायशास्त्रस्य रचयिता। महर्षि कणादं तु जानन्ति एव, स वैषयिकदर्शनस्य रचयिता। अतः तर्कसङ्ग्रहस्य रचनाकारः भवति अन्नभट्टः एव। गौतमः न्यायशास्त्रस्य, कणादः वैषयिकदर्शनस्य एव रचनाकारः वर्तन्ते एव। अतः ज्ञातवन्तः एव तर्कसङ्ग्रहस्य कर्ता कः अस्ति? तर्कसङ्ग्रहस्य कर्ता अथवा रचनाकारः भवति अर्णभट्टः इति। परवर्ती प्रश्नं प्रति गच्छामः। न्यायदर्शने जगत्कर्ता कः? 12 प्रश्नः अस्ति न्यायदर्शने जगत्कर्ता कः अस्ति? प्रकृति, अदृष्टं, माया, ईश्वरः। न्यायदर्शने जगत्कर्ता कः अस्ति? प्रकृतिः, अदृष्टं, माया, ईश्वरः। पश्यामः चेत् अत्र समीचीनविकल्पः भवति न्यायदर्शने जगत्कर्ता भवति ईश्वरः एव। न्यायदर्शनस्य जगत्कर्ता ईश्वरः। न्यायदर्शने कति गुणाः सन्ति? न्यायदर्शनस्य गुणानां विषये अत्र प्रश्नं करोति। न्यायदर्शने कति गुणाः सन्ति? 3, 24, 9, 7। न्यायदर्शनस्य गुणानां संख्या का अस्ति?
पश्यामः चेत् तत्र समीचीनविकल्पः भवति एव न्यायदर्शनस्य गुणानां संख्या अस्ति 24 इति समीचीनविकल्पः भवति न्यायदर्शनस्य गुणानां संख्या अस्ति 24 परवर्ती प्रश्नः अस्ति न्यायसूत्रनामके ग्रन्थे कति अध्यायाः सन्ति न्यायसूत्रनामक यद् ग्रन्थम् अस्ति न्यायशास्त्रं तत्र कति अध्यायाः सन्ति इति प्रश्नं करोति एव समानप्रश्नः अस्ति एव पूर्वमपि एतादृशप्रश्नस्य उत्तरम् अहम् उक्तवान् अत्र पुनश्च सामान्यरूपेण परिवर्त्य एव अत्र लिखति प्रश्नं न्यायसूत्रनामक ग्रन्थस्य कति अध्यायाः सन्ति समीचीनविकल्पः भवति एव 5 अध्यायाः सन्ति एव परवर्ती प्रश्नः अस्ति न्यायमतेन इदं द्रव्यं न भवति एतेषु कः द्रव्यं न भवति मनः वायुः तमः कालः अत्र प्रश्नं करोति न्यायमतानुसारम् एतेषु कः द्रव्यं न भवति द्रव्यम् इत्युक्ते पदार्थः न भवति मनः इति अस्ति वायुः इति अस्ति तमः इति अस्ति किन्तु कालः इति किमपि विकल्पः तत्र न आसीत् एव अतः अत्र सम्यक् विकल्पः भवति एव कालः इति न्यायमतानुसारम् एतेषु द्रव्यं न भवति कालः इति परवर्ती प्रश्नं प्रति गच्छामः अनुमाने अवयवानां संख्या कियती अनुमाने अवयवानां संख्या का अस्ति 3 7 5 9 अनुमाने अवयवानां संख्या कियत् का भवति एव 3 7 5 9 समीचीनम् उत्तरं ये जानन्ति वक्तुमर्हन्ति एव अनुमाने अवयवानां संख्या का अस्ति अनुमाने अवयवानां संख्या भवति 3 एव अनुमानानुगुणं यदि अवयवानां संख्यां यदि पश्यामः तत्र संख्या भवति 3 एव परवर्ती प्रश्नं प्रति गच्छामः न्यायदर्शनं मन्यते व्यक्तिवादः अध्यात्मवादी वस्तुवादी न्यायवादी 17 प्रश्नः अस्ति एव न्यायदर्शनं मन्यते व्यक्तिवादी अध्यात्मवादी वस्तुवादी न्यायवादी समीचीनम् उत्तरं ये जानन्ति वक्तुमर्हन्ति एव न्यायदर्शनं किं मन्यते इति पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव वस्तुवादी न्यायदर्शनं भवति वस्तुवादी एव भवति एव परवर्ती प्रश्नं प्रति गच्छामः न्यायसूत्रेषु कस्य खण्डनं विद्यते एतेषु न्यायसूत्रेषु कस्य खण्डनं भवति एव विज्ञानवादस्य अज्ञानवादस्य समष्टिवादस्य शून्यवादस्य समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव न्यायदर्शने अथवा न्यायसूत्रेषु कस्य खण्डनं विद्यते इति प्रश्नं करोति एव पश्यामः चेत् तत्र समीचीनं विकल्पं भवति न्यायसूत्रेषु शून्यवादस्य एव खण्डनं भवति न्यायसूत्रेषु कस्य खण्डनं भवति शून्यवादस्य एव खण्डनं भवति एव परवर्ती प्रश्नं प्रति गच्छामः ज्ञानस्य अनुमेयत्वम् अङ्गीकुर्वन्ति के ज्ञानस्य अनुमेयत्वम् अङ्गीकुर्वन्ति के चार्वाक बौद्धाः प्रभारकाः प्रभाकराः न्यायिकाः 19 प्रश्नः अस्ति ज्ञानस्य अनुमेयत्वम् अङ्गीकुर्वन्ति के चार्वाक दार्शनिकाः बौद्ध दार्शनिकाः प्रभाकर दार्शनिकाः न्यायिकाः समीचीनं विकल्पः अत्र भवति न्यायिकाः ये न्यायिकाः भवन्ति ते एव ज्ञानस्य अनुमेयत्वमेव अङ्गीकुर्वन्ति एव एतद् भवति अत्र समीचीनविकल्पः ज्ञानस्य अनुमेयत्वं कः अङ्गीकरोति अथवा के अङ्गीकुर्वन्ति न्यायिकाः एव ज्ञानस्य अनुमेयत्वमेव अङ्गीकुर्वन्ति एव परवर्ती प्रश्नं प्रति गच्छामः अन्तिमप्रश्नः अस्ति न्यायमतानुसारेण प्रत्यक्षं ज्ञानं किम् अस्ति न्यायमतानुसारं प्रत्यक्षज्ञानं किम् अस्ति योगार्थसन्निकर्षजन्मय इन्द्रियार्थसन्निकर्षजन्यं पदार्थसन्निकर्षजन्यं तत्त्वार्थसन्निकर्षजन्यं न्यायमतानुसारेण प्रत्यक्षज्ञानं किं भवति इति प्रश्नं करोति एव पश्यामः चेत् तत्र समीचीनविकल्पः भवति इन्द्रियार्थसन्निकर्षजन्यम् इति इन्द्रियार्थसन्निकर्षजन्यम् इति न्यायमतानुसारेण प्रत्यक्षज्ञानं भवति एव मित्राणि एतदेव अद्यतनसत्रमासीत् यत्र वयं चर्चां कृतवन्तः न्यायदर्शनविषये संक्षेपरूपेण पुनश्च तदाधारीकृत्य परीक्षोपयोगी केचन प्रश्नानां विषये अपि चर्चां कृतवन्तः एव पुनः मिलामः आगामिसत्रे तत्र इतोपि अन्यदर्शनानां विषये अपि चर्चां कुर्मः तावत्पर्यन्तं विरमामि जयतु भारतं वदतु संस्कृतं वन्दे मातरं धन्यवादः मित्राणि नमस्कारः पुनः मिलामः।